अथ सिन्दूरपूजा। अथ तक्षं वरोक्ष्यामि विवां पदं केशवस्य महावाक्यं विन्ती चैव पितामह। सर्वशास्त्रपठेत् विव्र सिन्दूरं न च पूजितं विवाहे च समापन्न तस्य कर्म समाभव। पुण्यौवाच एकप्राणश्रिया पुरुषन्ति ते यज्ञकर्मणि तव दिने महापुण्य अवदिने श्रिया धन। आचार्योवाच शिवसादिजमूर्ते च हेमन्ते धनमतण्डले ताम्रपात्रं च सिन्दूरं वेद वेदाङ्गपारगः विना वेदं कथं यज्ञ विना तोयेन बीजकं विना दानगतं नाम विना बाल्यगतं गृह विना ज्ञानगतं स्वर्गी विना प्रीतिगतं भवेत्। ब्रह्मोवाच पहानन्तो वर्षा चैव धान्यरूपे गुरोपक न क्रोधेन स्थिता वृद्धि यपीतिगृहमाश्चरेत्। आधारं संस्कारं कुर्यात् न मूर्खो इति लक्षणं। पुण्यौवाच एकप्राणशरीरं च जीवतं च प्रताजति प्रभागेन समत्पन्ना तिष्ठन्ति आत्मचक्षुषा। नारदौवाच दिजितो दिमानो चैव परद्वारे गृहेषु च दुन्दुरोन्मुखोश्चेति षडते मृगलक्षणं स्वरूपाय च लक्षणानि ययितो हितपन्नगा तजो चैव कृतं योदा दादातुल्यं बृहस्पति सिन्दूरेण लोचनाय तिलकाकरायते। गणेशो विघ्नहर्ता च ब्रह्मालोक जगद्गुरु स्वयं लक्ष्मी स्वयं विष्णु उमाया च शिवं भवेदेवा धर्मा भवेत् नित्यं कार्तिकेय स्वयं सर्वाणि तानि देवानि दाम्पत्यो तिलकं शुभम्।